किमत्र चित्रं यदि कामसूर्भूः वृत्ते स्थितस्याधिपतेः प्रजानाम् अचिन्तनीयस्तु तव प्रभावो मनीषितं द्यौरपि येन दुग्धा किम अत्र चित्रं यदि कामसूः भूः वृत्ते स्थितस्य अधिपतेः प्रजानाम् अचिन्तनीयः तु तव प्रभावः द्यौः न मनीषितं द्यौः अपि येन दुग्धा कौत्सः वदति इदानीं कश्चन योग्यः राजा अस्ति इति चिन्तयतु सः राजा यदि दिग्विजयं करोति धनसंग्रहणार्थं सर्वत्र गच्छति चेत् भूमिः तस्मै प्रभूतं धनं ददाति योग्यः राजा अस्ति चेत् तस्य निमित्तं भूमिः किं करोति इति चेत् कामसूः भवति भूमिः कामसूः नाम कामं सूते इति कामसूः कामधेनुः इत्यस्ति किल यद्यदिच्छामः तद् ददाति एवमेव भूमिः कामसूः भवति नाम कामं सूते यद्यदिच्छति तद् भूमिः ददाति धान्यम् इच्छति धनमिच्छति अन्यत् किञ्चित् इच्छति चेत् राजा भूमिः ददाति तत्र आश्चर्यं किमपि नास्ति किमर्थमिति चेत् यः वृत्ते स्थितः अस्ति वृत्तं नाम चारित्र्यं सच्चारित्र्यवान् राजा अस्ति चेत् तस्य विषये भूमिः कामसूः भवति इत्यत्र आश्चर्यं किमपि नास्ति योग्यः राजा अस्ति चेत् सः राजा यद्यद् इच्छति तत्सर्वमपि भूमिः ददाति इत्यत्र आश्चर्यं किमपि नास्ति यतः भूमिः इत्युक्ते सामान्या न खलु रत्नगर्भा वसुन्धरा अस्ति इति वदन्ति भूम्यां सर्वमस्ति भूमिः इच्छति चेत् योग्यः राजा अस्ति चेत् सः राजा यद्यदिच्छति सर्वमपि भूमिः ददाति तत्र आश्चर्यं किमपि नास्ति अतः वृत्ते स्थितस्य प्रजानामधिपतेः प्रजानामधिपतिः राजा यः अस्ति सः यदि वृत्ते स्थितः अस्ति वृत्तं नाम चारित्र्यं चारित्र्ये स्थितः अस्ति चेत् नाम सद्गुणवान् राजा अस्ति चेत् तस्य विषये भूमिः कामसूः अस्ति चेत् किं चित्रम् आश्चर्यं किमपि नास्ति कोऽपि राजा अस्ति सद्गुणवान् अस्ति चेत् भूमिः सर्वं ददाति तत्र आश्चर्यं किमपि नास्ति अतः भूमिः भवते सर्वं ददाति भवतः स्पेशालिटी किमिति चेत् अन्ते वदति तव प्रभावः अचिन्तनीयः भवतः प्रभावस्तु चिन्तयितुमेव न शक्यते तावान् अधिकः किमर्थमिति चेत् मनीषितं द्यौः अपि दुग्धा भवान् यदिष्टवान् तत् भूमिः न दत्तवती इदानीं कः दत्तवान् आकाशः दत्तवान् द्यौः नाम आकाशं आकाशेनापि यदि एवं दुग्धमस्ति दुग्धमंದ್ರೆ ಮಳೆಗರೆಯಲ್ಪಟ್ಟಿದ್ದು ಆಕಾಶವೇ ಹೀಗೆ ಮಳೆಗರೀತಲ್ಲ ಇದು ಸುವರ್ಣಸ್ಯ ವೃಷ್ಟಿಮ್ ಅಕರೋತ್ किल एतद् भवतः विषय अन्येषां राज्ञां विषये भूमिः ददाति इति तु सत्यं राजा चारित्र्यवान् अस्ति चेत् भूमिः ददाति तत्र आश्चर्यं किमपि नास्ति भवतः प्रभावः एषः अस्ति भवता यत् मनीषितं नाम इष्टम् अभिलषितं यदस्ति तत् द्यौः अपि दुग्धा अस्ति आकाशेनापि तद् वर्षितमस्ति भवान् ततः अपि दोहनं कृतवान् अस्ति एषः भवतः विशेषः तर्हि वृत्ते स्थितस्य सद्वृत्ते नाम सच्चारित्र्ये वर्तमानस्य वृत्ते स्थितस्य सच्चारित्र्ये वर्तमानस्य प्रजानाम् अधिपतेः प्रजेश्वरस्य राज्ञः महाराजस्य
स्थितस्य प्रजानामधिपतेः भूः भूमिः कामसूः अपेक्षितं सर्वं ददाति कामसूः यदि अत्र चित्रं किम् तादृशः राजा यद्यदिच्छति सर्वं भूमिः ददाति इत्यत्र चित्रं किम् आश्चर्यं किम् तव प्रभावः अचिन्तनीयः किन्तु तव प्रभावः अस्ति स अचिन्तनीयः चिन्तयितुं न शक्यः कः इति चेत् येन भवता मनीषितं यत् द्यौः अपि दुग्ध ಯಾರಿಂದ ಆಕಾಶದಿಂದಲೂ ಕರೆಯಲ್ಪಟ್ಟಿತೋ ಅಂತಹ ನಿನ್ನ ಪ್ರಭಾವ ವಿಶೇಷವಾದ್ದು ಏನ ಮನೀಷಿತಂ ದ್ಯೌಃ ಅಪಿ ದುಗ್ಧಾ ತಸ್ಯ ಭವತಃ ಪ್ರಭಾವಃ ಅತ್ಯಂತಂ ಅಧಿಕಃ ಅನ್ವಯಃ ಏವಂ ತರ್ಹಿ ವೃತ್ತೇ ಸ್ಥಿತಸ್ಯ ಪ್ರಜಾನಾಮಧಿಪतेः भूः कामसूः यदि अत्र चित्रं किम् तव प्रभावः अचिन्तनीयः येन मनीषितं द्यौः अपि दुग्धा एवम् अन्वयः कामसूर्भूः कामसूः भूः विसर्गसन्धिः रेफः स्थितस्य अधिपतेः स्थितस्याधिपतेः सवर्णदीर्घसन्धिः अचिन्तनीयस्तु अचिन्तनीयः तु विसर्गसन्धिः सकारः प्रभावो मनीषितं जानन्ति द्यौरपि द्यौः अपि द्यौरपि विसर्गसन्धिः रेफः अत्र समासः इति नास्ति कामं सूते इति कामसूः इति एकं लिखन्तु तावदेव न चिन्तनीयः अचिन्तनीयः तावदेव पर्याप्तं कः कः कामसु काम तद् उपपदसमासः इति वदति कामं सूते इति कामसूः पठामः तर्हि किमत्र चित्रं यदि कामसूर्भूः वृत्ते स्थितस्याधिपतेः प्रजानाम् अचिन्तनीयस्तु तव प्रभावो मनीषितं द्यौरपि येन दुग्धा आशास्य मन्यत् पुनरुक्तभूतम् श्रेयांसि सर्वाण्यधिजग्मुषस्ते पुत्रं लभस्वात्मगुणानुरूपम् भवन्तमीड्यं भवतः पितेव आशास्यम् अन्यत् पुनरुक्तभूतम् श्रेयांसि सर्वाणि अधिजग्मुषः ते पुत्रं लभस्व आत्मगुणानुरूपम् भवन्तम् ईड्यं भवतः पिता इव इति पदविभागः कौत्सः वदन्नस्ति भवान् इदानीमेव सर्वाणि श्रेयांसि अधिगतवान् अस्ति श्रेयः उत्तमम् इति वदामः किल श्रेयः कन्नडभाषायामपि प्रयुज्यते श्रेयस्य शब्दः श्रेयो श्रेयोभिलाषी इति वयं लिखामः श्रेयः अस्तु इति वदन्ति भवतः सर्वविधं श्रेयः अपि इदानीमेव भवता प्राप्तमस्ति सर्वाणि श्रेयांसि भवान् इदानीमेव अधिजग्मिवान् अस्ति लिखन्तु अधिजग्मिवान् इति
अधिजग्मिवान् अधिगतवान् प्राप्तवान् इत्यर्थः अधिजग्मिवान् अस्य विशेषः अस्ति एषः अपि क्वसु प्रत्ययान्तः शब्दः क्वसु इत्येकः प्रत्ययः अस्ति पूर्वमपि कदाचित् आगतमासीत् क्वसु इत्येकः प्रत्ययः अधिजग्मिवान् रूपाणि एवं भवन्ति अधिजग्मिवान् अधिजग्मिवांसौ अधिजग्मिवांसः अधिजग्मिवांसम् अधिजग्मिवांसौ अधिजग्मुषः इति भवति तत्र द्वितीया बहुवचनम् अधिजग्मुषः षष्ठी अपि तथैव अधिजग्मुषः इति भवति अधिकं चिन्तां न करोतु एतद् क्वसु प्रत्ययान्तरूपम् इति जानन्तु अधिजग्मुषः इत्यस्य अर्थं लिखन्तु सर्वं प्राप्तवतः श्रेयांसि सर्वाणि प्राप्तवतः तव सर्वाणि श्रेयांसि अधिजग्मुषः नाम प्राप्तवतः ते अन्यत् आशास्यं पुनरुक्तभूतं भवति भवान् श्रेयांसि सर्वाणि प्राप्तवान् अस्ति अहम् इदानीं भवतः भवान् धनवान् भवतु कीर्तिमान् भवतु कलत्रवान् भवतु इति अहम् आशीर्वादं करोमि चेत् तत्सर्वं पुनरुक्तमेव भवति प्राप्तवान् एव अस्ति इदानीं भवतः समीपे धनं तावदस्ति कीर्तिः अस्ति पत्नी अस्ति सर्वमस्ति अतः वदामि चेत् किं भवति पुनरुक्तभूतं भवति तो उक्त्वा प्रयोजनं नास्ति किमर्थमिति चेत् भवान् इदानीमेव सर्वाणि श्रेयांसि अधिजग्मिवान् अस्ति अतः सर्वाणि श्रेयांसि अधिजग्मुषः ते आशास्यं नाम आशंसा कर्तुं योग्यम् अहं यद्यद् वदामि तत्सर्वमपि किं भवति पुनरुक्तभूतं भवति अतः अहं तत् किमपि न वदामि अतः एकमेव आशीर्वादं करोमि किं करोमि इति चेत् पुत्रं लभस्व भवान् एकं योग्यं पुत्रं लभताम् पुत्रं लभस्व कीदृशः पुत्रः भवेत् इति चेत् आत्मगुणानुरूपः भवतः ये सद्गुणाः सन्ति तद्गुणानाम् अनुरूपः एव आत्मगुणानुरूपं पुत्रं लभस्व कथम् इति चेत् भवन्तमीड्यं भवतः पितेव भवतः पिता दिलीपमहाराजः आसीत् सः दिलीपमहाराजः भवन्तं प्राप्तवान् भवान् कीदृशः अस्ति इति चेत् ईड्यः स्तुत्यः स्तवनं कर्तुं योग्यः श्लाघ्यः भवतः पिता स्तुत्यं भवन्तं यथा प्राप्तवान् तद्वदेव भवानपि एकं स्तुत्यं पुत्रं प्राप्नोतु एतदेव अहम् इच्छामि अन्यत् किमपि आशंसनं न करोमि किमर्थमिति चेत् भवान् सर्वम् इदानीमेव प्राप्तवान् अस्ति अहं यदि वदामि सर्वमपि पुनरुक्तभूतं भवति अतः केवलम् एकमेव अपेक्षे किमिति चेत् भवान् आत्मगुणानुरूपं पुत्रं प्राप्नोतु कः इव इति चेत् कम् इव इति चेत् ईड्यं भवन्तं भवतः पिता यथा प्राप्तवान् तथा भवानपि योग्यं पुत्रं प्राप्नोतु तर्हि अन्वयः एवं प्रथमवाक्यस्य सर्वाणि श्रेयांसि अधिजग्मुषः सर्वाणि श्रेयांसि प्राप्तवतः ते नाम भवतः अन्यत् आशास्यम् अन्यत् आशंसनं यदि क्रियते तत् पुनरुक्तभूतं पुनरुक्तमेव भवति अतः आत्मगुणानुरूपं पुत्रं लभस्व स्वस्य गुणानाम् अनुरूपम् एकं पुत्रं भवान् लभतां त्वं लभस्व कथमिव इति चेत् ईड्यं भवन्तं स्तुत्यं भवन्तं भवतः पिता इव भवतः पिता यथा प्राप्तवान् तथा भवान् अपि प्राप्नोतु कथमभवत् वा तर्हि अन्वयं पुनः वदामि सर्वाणि श्रेयांसि अधिजग्मुषः अर्थः लेखनीयः प्राप्तवतः ते नाम तव तव अन्यत् आशास्यं पुनरुक्तभूतम्
अन्यत् आशास्यं पुनरुक्तभूतं तस्मात् कारणात् आत्मगुणानुरूपं पुत्रं लभस्व कमिव इति चेत् ईड्यं भवन्तं भवतः पिता इव ईड्यं भवन्तं भवतः पिता इव अर्थमभवत् वा आशास्यम् अन्यत् पुनरुक्तभूतं श्रेयांसि सर्वाणि अधिजग्मुषः सर्वाण्यधिजग्मुषः अधिजग्मुषः ते अधिजग्मुषस्ते विसर्गस्य सकारादेशः लभस्व आत्मगुणानुरूपं लभस्वात्मगुणानुरूपं सवर्णदीर्घसन्धि लभस्व आत्मगुणानुरूपं लभस्वात्मगुणानुरूपं भवन्तम् ईड्यं भवत पिता इव पितेव पितेव आशंसितुं योग्यम् आशास्यं तदेकं जानन्ति इत्युक्ते समासः न आशंसितुं योग्यम् आशास्यं तद्धितं रूपम् आशास्यं पुनरुक्तभूतं सर्वाणि श्रेयांसि सर्वाणि अधिजग्मुष एकं जानन्तु अधि अनन्तरं गम धातुः क्वसु प्रत्ययः इति ज्ञानं क्वसु प्रत्ययान्तं रूपम् अधिजग्विवान् इति प्रथमविभक्ति एकवचनं भवति अत्र विद्यमानं षष्ठीविभक्ति एकवचनम् अधिजग्मुषः ते द्वितीया बहुवचनमपि तथैव भवति पुत्रं लभस्व आत्मगुणानुरूपम् आत्मनः गुणाः आत्मगुणाः आत्मनः गुणाः आत्मगुणाः आत्मगुणानाम् अनुरूपम् आत्मगुणानुरूपम् आत्मगुणानाम् अनुरूपम् आत्मगुणानुरूपम् षष्ठी तत्पुरुष भवन्तमीड्यं भवतः पितेव आशास्यमन्यत् पुनरुक्तभूतं श्रेयांसि सर्वाण्यधिजग्मुषस्ते पुत्रं लभस्वात्मगुणानुरूपं भवन्तमीड्यं भवतः पितेव एवं रघोरौदार्यं समाप्तम्।